योगाद्धनञ्जया बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः दूरेण दीर्घ दूद श्लोक प्रारम्भ आगत दूरेण ह्यवरं ह्यवरं अर्धः पूर्तिय संयुक्ताक्षर ह्यवरं कर्म दूरेण हवरं कर्म बुद्धियोगाद् बुद्धि भूमिले आघात योगाद् योग योगा ए दीर्घ अर्ध नन्तर अर्धद मुन्दे धनञ्जय बुद्धियोगाद् धनञ्जय बुद्धौ शरणमन्वित् ಛ ಶರಣ ಶರಣ ಮನ್ ವಿಚ್ಛ ಆಘಾತಗಳ ಮೇಲೆ ಗಮನ ಕೊಡಬೇಕು ಮನ್ ವಿಚ್ಛ ಕೃಪಣಾಫಲಹೇತವಃ ಕೃಪಣಾಣ ದೀರ್ಘ ನಂತರ ವಿಸರ್ಗದ ಉಚ್ಚಾರಣೆ ತಗೊಳ್ಬೇಕು ಕೃಪಣಾಫಲಹೇತವಃ ನಾ ದರಾ ಪೂರ್ತಿ ಶ್ಲೋಕ ದೂ हवरं कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातिः उभेषु सुकृतदुष्कृते युज्यस्व योगः कर्मसु कौशलम् बुद्धियुक्तो भूमते युमेले यू मेले आघात बुद्धियुक्तो जहातिह शरणद कनेगे ह्रस्व जहातीह अन्तीर्घमाबा ಸುಕೃತ ದುಷ್ಕೃತೆ ಗಮನಿಸಿ ಎರಡನೇ ಚರಣದಲ್ಲಿ ಒಂದೇ ಒಂದು ಅಕ್ಷರದ ಮೇಲೆ ಆಘಾತ ಮೇಲೆ ಬಂದಿದೆ ದುಷ್ಕೃತೆನಲ್ಲಿ ದುಷ್ಕೃತೇನಲ್ಲಿ ಮೇಲೆ ಆಘಾತ ಮತ್ತೆಲ್ಲಿಯೂ ಆಘಾತ ಇಲ್ಲ ಉಭೇ ಸುಕೃತ ಉಭೇ ಸುಕೃತ ತಸ್ಮಾದ್ಯೋಗಾಯ ತಸ್ವ ಈ ಚರಣದಲ್ಲಿ ಆಘಾತಗಳ ಮೇಲೆ ಗಮನ ಕೊಡಬೇಕು तस्माद्योगाय तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् नोडोण पूर्तिश्लोक मूलगीतया प्रकार बुद्धियुक्तो जहातिह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्वयोगः कर्मसुकौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् कर्मजं बुद्धियुक्ताहि कर्मजं मुरुरस्व बुद्धियुक्ताहि बुद्धियुक्ताहि चरणद कोनेगे रस्वहि अदन्न दीर्घ माडबारदु बुद्धियुक्ताहि अंत ए रीति रस्व बरबेकु अंद्रे बुद्धियुक्ताहि ए रीति मन्दे नोडोण फलं त्यक्त्वा फलं त्यक्त्वा मनीषिणः निदीर्घ श्रीरस्व मनीषिणः जन्मबन्ध विनिर् विनिर्मुक्ता जन्मबन्ध विनिर्विनिर्मुक्ताफ पदं पदङ्ग गच्छन्त्य पदं गच्छन्त्य नामयम् ना, ना, श्लोक मूलगीतयप्रकारं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदङ्गच्छन्त्य नामयम्